वागर्थाविव संपृक्तो वागर्थ प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ। संस्कृत शौर्यम अनुसंधान संस्थान वाराणसी के तत्वाधान में ई कॉन्फ्रेंस का आज 7वां दिन है, जिसका विषय है राष्ट्रीय शिक्षा नीति 2020 के संदर्भ में भारतीय ज्ञान परंपरा। आज के जो वक्ता हैं प्रोफेसर ए सच्चिदानंद मूर्ति गुरुजी, आप आचार्य शिक्षा शास्त्र विभाग राष्ट्रीय संस्कृत विश्वविद्यालय तिरुपति से आप हैं। परमादरणीय आपका मैं संयोजक के रूप में आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। इस कार्यक्रम के अध्यक्ष प्रोफेसर नीलाप तिवारी गुरुजी की तरफ से मैं आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। जो संस्कृत शौर्यम अनुसंधान संस्थान के जो कार्यकर्ता हैं, जो पूरा परिवार है, परिवार के तरफ से भी मैं आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। आपका सानिध्य पूरे भारत के तिरुपति के भी बहुत से बच्चे शिक्षा के क्षेत्र में प्रभावित होते रहते हैं। आपके अनुसंधान के द्वारा बहुत से नए नए विश्वविद्यालय महाविद्यालयों में कार्य कर रहे हैं, जिसके आपका यश हम लोग उन शिष्यों के द्वारा सुनते रहते हैं। उसी में एक शिष्य हम भी हैं। आपका कभी भी जब व्याख्यान होते थे कोरोना काल में सुनकर बहुत प्रभावित थे, और यही मेरी इच्छा थी कि कब मैं संस्कृत शौर्यम अनुसंधान संस्थान में आपका आशीर्वाद हम लोग को मिले। मैं एक निवेदन किया, इतनी व्यस्तता के कारण 6 बजे आपका गीता पे व्याख्यान भी है कंटिन्यू 1 सप्ताह का। इसके व्यस्तता के कारण आपने गुरुजी मेरा निवेदन स्वीकार किया। मैं आजीवन आपका इसके आभारी रहूंगा, ऋणी रहूंगा। आप अपने शिष्य पर आशीर्वाद स्नेह हमेशा बनाए रहें। और सभी लोग जो भारत के शिक्षा के क्षेत्र में क्या परिवर्तन, नई शिक्षा नीति आई, क्या क्या परिवर्तन होंगे, कैसे शिक्षकों को रहना है, कैसे पाठ्य विषय तैयार होंगे, आज हम लोग गुरुजी से श्रीमुख से आशीर्वाद के वचन में सुनेंगे, जिसका विषय है राष्ट्रीय शिक्षा नीतौ भारतीय ज्ञान परंपरा आधारेण संस्कृत शिक्षकस्य इति कर्तव्यानि। शिक्षक के क्या कर्तव्य होंगे, आज शायद हम लोग गुरुजी के श्रीमुख से सुन करके, और हम आने वाले जो शिक्षक हैं वो भी प्रभावित होंगे, जो भी बनने वाले हैं, जो नूतन हैं वो भी, और जो कार्यरत हैं वो भी। बहुत आज का व्याख्यान गुरुजी के श्रीमुख से, क्योंकि हमने सुना है गुरुजी का। चलिए आइए आज हम लोग गुरुजी के श्रीमुख से आशीर्वाद वचन के रूप में कुछ नूतन आज हम लोग विचारों को सुनते हैं। धन्यवाद। नमस्कार। श्रीमन्मंगलधारणं श्रितजगत्वाञ्छावलीपूरणं कल्याणाभरणं कलावितरणं प्राणं कुसुम्भारुणं मञ्जीरावरणं महाकविमनःपङ्केरुहप्रेरणम् अम्बायाश्चरणं व्रजामि शरणं वाग्वैदुषीकारणं। नमस्सभाये। आदौ संस्कृत शौर्यम अनुसंधान संस्थान एवं अनया संस्थया एतद् उत्तम एतादृश सुहृत् अवकाशः मया प्राप्तः। अतः ये मत्कृते एतादृश सुवर्णावकाशं दत्तवन्तः अस्य संस्थायाः अध्यक्षाः आचार्य नीलाप तिवारी महोदयाः, एवमेव अत्र संस्थाये संयोजकाः सन्ति राजकुमार महोदयाः, तेभ्यः मत्पक्षतः अर्धान् एवं प्रणमान् अहं आदौ समर्पयामि। वस्तुतः 18 दिनानि यावत् गीता जयन्ती पुरस्कृत्य टीटीडी पक्षतः बकुलमाता मंदिरे गीता प्रवचनं प्रचलति। यत् समयं भवद्भिः निर्दिष्टमस्ति तस्मिन्नेव समये स च कार्यक्रमः मया अङ्गीकृतः। अतः मया प्रार्थितं किञ्चित् भवन्तः पूर्वं स्थापयितुं शक्नुवन्ति वा इति। अतः मम एवं प्रार्थनाम् अङ्गीकृत्य एते मत्कृते आनुकूल्यरूपेण अस्मिन् समये व्याख्यानं स्थापितवन्तः। तदर्थमपि तेषां कृते मत्पक्षतः आर्धान् धन्यवादान् व्याहरामि। सम्प्रति वयं विषयं प्रति साक्षात् विषयं प्रति प्रविशामः। मया स्वीकृतः विषयः भवति राष्ट्रीयशिक्षानीतौ भारतीयज्ञानपरम्परा आधारेण संस्कृतशिक्षकस्य इति कर्तव्यानि इति कश्चन विषयः मया स्वीकृतः। अमुं विषयम् आधारीकृत्य यथामति भवतां पुरतः एवम् अहम् उपस्थापयामि निर्दिष्टसमये एव।
तत्र आदौ किञ्चित् वयम् अवलोकयामः। वयं सर्वेपि जानीमः राष्ट्रीयशिक्षानीतिविषये कथनस्य आवश्यकतापि नास्ति। तथापि अस्माकं न्यू एजुकेशन् पालिसी राष्ट्रीयशिक्षानीति 2020 जुलै 29 दिनाङ्के कस्तूरिरङ्गराजन् अध्यक्षे एषा शिक्षानीति आविर्भूता। वस्तुतः वयं प्रत्यक्षरूपेण वा परोक्षरूपेण वयं साक्षात् मुक्तकण्ठेन वक्तुं शक्नुमः एषा राष्ट्रीयशिक्षानीति किमर्थम् इति प्रश्नकरणे सति भारतीयतायाः आनयनार्थमेव एषा शिक्षानीतिः आगता इति। यतः वयं सम्पूर्णम् एतद् NEP न्यू एजुकेशन् एकवारं वयम् अवलोकयामः। तत्र कम्प्लीट् 1835 मध्ये मेकाले कारणेन यद् शिक्षाक्षेत्रे परिवर्तनं जातम्, इदानीमपि तस्मिन्नेव पाश्चात्य अनुकरणे अस्माकं जीवनं शिक्षाक्षेत्रं प्रचलति। तत् दूरीकर्तुम् एका भारतीयता अस्माकं प्राचीनभारतीयतायाः आनयनम् अनया एवम् आविष्कृता वर्तते। तद् वयं सर्वेपि सोत्साहेन वक्तुं शक्नुमः। तत्र बहवः बहुविधरूपेण प्रायः 2.5 सजेशन्स् एवं सम् लाक्स् पीपुल् सजेशन् परामर्शं दत्तवन्तः। सहस्राधिक आचार्याः भिन्नभिन्नविश्वविद्यालयात् बहवः अस्मिन् कार्यं कृतवन्तः। तद् एकम् अस्माभिः स्वीकरणीयमस्ति। तर्हि राष्ट्रीयशिक्षानीतौ भारतीय इदानीं सर्वत्र वयं पश्यामः IQS इति प्रचलति, इण्डियन् नालेड्ज् सिस्टम् इति प्रचलति। आदौ यदि वयं कथयामः, यदि वयं चर्चां कुर्मः, भारतीयज्ञानपरम्परा इत्यस्य को अर्थः? भारतीयज्ञानपरम्परा नाम भारतीयानां नाम अस्माकं प्राचीनपूर्वजानां ये सम्प्रदायाः, ये आचाराः, यद् जीवनविधानं, या जीवनशैली आसीत् तत्सर्वमपि भारतीयज्ञानपरम्परायाम् अन्तर्भवति। यतः अस्माकं प्राचीनपूर्वजाः यद् आचरितवन्तः, यद् कृतवन्तः, मूल्यानाम् आधारेण जीवनं यापितवन्तः, तत्रापि अस्माकम् आचारेषु वैज्ञानिकता आसीत्। सैन्स् अपि तेषां चिन्तनं वैज्ञानिकचिन्तनम् आसीत्। समाजहिताय लोककल्याणाय तेषां जीवनम् आसीत्। अतएव सर्वत्र इदानीं सर्वत्र वयं पश्यामः भारतीयज्ञानपरम्परा नाम तत्र किमपि नास्ति, अस्माकं पूर्वजानां सम्प्रदायः जीवनविधानम् एकवारं वयं पुनः आनयामः। पुनः आनेतुमेव एषः प्रयत्नः। संगोष्ठी भवतु, कार्यशाला भवतु, भिन्नभिन्नकार्यक्रमाः सर्वत्र इदानीम् IQS कृते विश्वविद्यालयेषु पृथक् विभागः अपि इदानीम् आविष्कृतः वर्तते बहुषु विश्वविद्यालये। किमर्थं नाम अनेन व्याजेन भारतीयतायाः आनयनं वयं कर्तुं शक्नुमः। मित्राणि, वस्तुतः वयं भारतशब्दस्य एव यदि वयं भारतशब्दम् यदि वयं शृण्मः, तत्र तस्य वैशिष्ट्यं वयं ज्ञातुं शक्नुमः। वयं सर्वेपि भरतवंशीयाः भारतीयाः वयं जानीमः, परन्तु भारतशब्दस्य यदि वयं सूक्ष्मरूपेण अवलोकयामः, भायां रताः भारताः इति उच्यते। भासृदीप्तौ इत्यर्थे तत्र भायां रताः नाम वयं सर्वेपि सर्वदा सर्वावस्थासु वयं प्रकाशं वाञ्छामः। वयम् अन्धकारं न वाञ्छामः, वयं प्रकाशं प्रति गच्छामः। समाजहिताय लोककल्याणाय भारतीयानां जीवनं वर्तते। अतः भारतशब्देन श्रवणेन एव भारतदेशस्य महत्त्वं, भारतीयानां वैशिष्ट्यं, भारतीयज्ञानपरम्परायाः औन्नत्यं वयं ज्ञातुं शक्नुमः। तद्वर्तते अस्माकं भारतशब्दस्य। भवन्तः अन्येषां देशानां नामानि एकवारं पश्यन्तु, तत्र किमपि औचित्यं न भवति, परन्तु भारतशब्दश्रवणे सति एतादृशमहत्त्वं वयं ज्ञातुं शक्नुमः। तर्हि अत्र विषयं प्रति नाम राष्ट्रीयशिक्षानीतौ भारतीयज्ञानपरम्परा आधारेण संस्कृतशिक्षकस्य कर्तव्यं किमस्ति? अत्र केवलं संस्कृतशिक्षकस्य कर्तव्यं न, सर्वेषां वस्तुतः राष्ट्रीयशिक्षानीतिरचनासन्दर्भे तत्र 4 प्रधानांशाः आधारभूतेन स्वीकृताः। एकं तु छात्राः, एवं अध्यापकाः, एवं परिवारजनाः, एवं समाजः। सैकालजिकल रूपेण एतान् सर्वान् तत्र क्रोडीकृत्य संयोज्य कथं भवितव्यम् अग्रिमे। अतः मल्टिपल एंट्री मल्टिपल एग्जिट किमर्थम् आगतम्? शिक्षाद्वारा यद् अन्तः विद्यमानकौशलमस्ति छात्राणां तद् बहिरानयनार्थम्। यदि वयं शिक्षाक्षेत्रं प्रति वयं प्रविशामः, तत्र नावीन्यम् आनेतव्यम्। भारतीयज्ञानपरम्परायाः आविष्कारः अस्माभिः करणीयः।
तत्र प्रत्येकरूपेण संस्कृतशिक्षकाणाम् इतोपि तत्र उत्तरदायित्वं तत्र भुजस्कन्धस्य उपरि भवति। यतः एकवारं वयं किञ्चित् सूक्ष्म एकम् एग्जाम्पल् वदामि। सर्वेपि वदन्ति IQS इति वदन्ति, इण्डियन् नालेड्ज् सिस्टम्, भारतीयज्ञानपरम्परा क्या है इसमें, भारतीयज्ञानपरम्परायां किं वैशिष्ट्यम् अस्ति भो, तद् किमर्थम् इदानीं फॉलो करणीयम्? अत्र एकं प्रश्नं पृच्छामि। अस्माकं स्वातन्त्र्यं कदा आगतम् इत्युक्ते वयं सर्वे मुक्तकण्ठेन वदामः, आगस्ट् 15 दिनाङ्के अस्माकं स्वातन्त्र्यम् आगतम्। अस्माकं दिनोत्सवः कदा अस्माभिः आचर्यते नाम जनवरी 26 वयं गणतन्त्रदिनोत्सवम् आचरामः। तर्हि एतेषु दिनेषु स्वातन्त्र्यम् अस्माभिः प्राप्तं, दिनोत्सवम् अस्माभिः आचर्यते। परन्तु अस्माकम् इतोपि भारतीयता कुत्र अस्ति इति वयं वक्तुं कुत्र एवं विषयः वर्तते नाम, तत्र वयं मुक्तकण्ठेन सोत्साहेन बहु सगर्वेण सर्वेपि भारतीयाः इदानीम् IQS द्वारा भारतीयज्ञानपरम्परा विषये प्रचलति, तत्र वयं मुक्तकण्ठेन वक्तुं शक्नुमः इदानीम् अस्माकं सम्पूर्णस्वातन्त्र्यं जून् 21 दिनाङ्के आगतमस्ति। किमर्थं जून् 21 नाम जून् 21 योग दिवसोत्सवः। तद् योग केषां सम्पत् वर्तते? भारतीयानां सम्पत् अस्ति। भारतीय ज्ञानपरम्परायाम् एकं सम्पत् अस्माकं भारतीय सम्पत् भवति योग। तद् योग अस्माकं संस्कृतसम्बन्धम् अस्ति। संस्कृतशिक्षकाः सगर्वेण वक्तुं शक्नुवन्ति। तर्हि इदानीं प्रपञ्चे प्रायः 177 कण्ट्रीस् देशेषु सर्वत्र एवं योगाचरणं कुर्वन्ति नाम तद् भारतीयानां सम्पत्। एतद् भवति भारतीयज्ञानपरम्परायाः वैशिष्ट्यम्। अस्माकं पूर्वमासीत् योगस्य महत्त्वं वयं बहुवारं श्रुतवन्तः, बहुवारम् आचरितवन्तः, परन्तु आधारभूतं कदापि न जातं। परन्तु जून् 21 दिनाङ्के इदानीं प्रपञ्चे सर्वेपि जनाः तत्र देशकालजातिमतभेदं विना सर्वेपि जनाः योगाचरणं कुर्वन्ति इत्यस्य तद् अस्माकं भारतीयसम्पत् इति वयं वक्तुं शक्नुमः। तर्हि अत्र संस्कृतशिक्षकस्य किम् उत्तरदायित्वम् अस्ति भारतीयज्ञानपरम्परा एवं आधारविषये नाम, तत्र संस्कृतशिक्षकः इत्युक्ते इदानीं किं जायमानमस्ति, सर्वेपि किं शृण्वन्तः, किं जानन्ति नाम, संस्कृतः शिक्षकः नाम सर्वदा सः कक्षायां प्रविश्य एवं काव्यानि नाटकानि एवं रूपेण पाठयति। नाम वयं केवलं वाक्येन एवं वयं शृण्मः, संस्कृतं पठ आधुनिको भव इति वयं बहुवारं वयं शृण्मः। परन्तु संस्कृतशिक्षकेषु भारतीयसंस्कृतेः पोषकाः भवन्ति संस्कृतशिक्षकाः। अस्माकं सर्वेषाम् उपरि एवं बहु उत्तरदायित्वम् अस्ति तत्र भारतीयज्ञानपरम्परा संरक्षणविषये भवतु एव। कथं वयं कर्तुं शक्नुमः इति सामान्यतया मम मनसि यदि चिन्तनम् आगतं तद् भवतां पुरतः उपस्थापयामि। आदौ समावेशितपाठ्यक्रमः आचरणीयः अस्माभिः। संस्कृतशिक्षकाः ये भवन्ति ते एकवारं चिन्तनं कुर्वन्तु, समावेशितपाठ्यक्रमः। समावेशितपाठ्यक्रमः नाम भवान् यद् पाठ्यक्रमे यद् भवति, यद् भवान् पाठयन् भवति, तत्र अन्येषां विषयाणां समावेशः तत्र कर्तुं शक्यते। फॉर एग्जाम्पल भवान् काव्यं यदि पाठयति तत्र ICT प्रयोगं कृत्वा भवान् पाठयतु। नाटकं यदि पाठयति भवान् ICT उपयोगं कृत्वा पाठयतु। एवं रूपेण वयं वक्तुं शक्नुमः। तत्र बहवः विषयाः, तत्र प्राविधिकसम्बन्धविषयाः, तत्र एकम् अहं भवतां कृते एकम् उदाहरणं वदामि। उदाहरणार्थं भवान् मेघसन्देशं पाठयति, नो चेत् अभिज्ञानशाकुन्तलं पाठयति। ग्रीवाभङ्गाभिरामं मुहुरनुपति सेन्दने बद्धवृष्टिः इति पाठनसन्दर्भे सैद्धान्तिकरीत्या बहु विस्तृतरूपेण भवान् पाठयन् अस्ति, व्याख्यानं कुर्वन् अस्ति। परन्तु कदा छात्राः प्रत्यक्षविधिना ते कदा अवगन्तुं शक्नुवन्ति नाम, यदा भवान् प्रत्यक्ष उपकरणम् उपयुज्य तादृश श्लोकान् यदि भवान् ICT माध्यमेन भवान् पाठयति, तत्र अन्तिमवेदि बहुतरं स्तोकमुर्वीं प्रयाति। यदि व्याख्यानस्य अपेक्षा अस्मिन् सन्दर्भे साक्षात् भवान् लैव् प्रदर्शयति चेत् छात्राः एवं सरलरूपेण, अत्यन्त सरलरूपेण अवगन्तुं शक्नुवन्ति। अत एव समावेशितपाठ्यक्रमः। एवं यदा भवान् मेघसन्देशं पाठयति तत्र ICT उपयुज्य कथं भौगोलिकवर्णनं कालिदासः कृतवान्, उज्जयिनी नगरं गन्तुं कथं तत्र भिन्नभिन्न उपायान् एवं तत्र प्रतिपादितान्, गमनसन्दर्भे काः काः नद्यः समागताः,
के पर्वताः आसन्, कथं तत्र वर्णनं कृतवान्, नूतनरूपेण किं किं तत्र प्रतिपादितवान्, एतद् भवान् प्रत्यक्षरूपेण संस्कृतशिक्षकाः तद् पाठयितुं शक्नुवन्ति। एवं रूपेण इतोपि किञ्चित् अग्रे गच्छामः। अस्माकं भारतीयज्ञानपरम्परायां पूर्वमेव उक्तवान्, अस्माकं प्राचीनाः ये भवन्ति तेषाम् आचाराः, तेषां सम्प्रदायाः, तेषां चिन्तनं, तेषां जीवनविधानं, तेषु वैज्ञानिकता। तर्हि संस्कृतशिक्षको भूत्वा अस्माभिः एवं चिन्तनं करणीयं, पाठनसन्दर्भे भारतीयतायाः आनयनं कर्तुं शक्यते वा, परम्परायाः अस्माकं परम्परायां विद्यमानवैज्ञानिकताम् आनयितुं शक्यते वा इति चिन्तनं कुर्यात्। तदर्थं किं करणीयम्? आदौ स्वसंस्कृतिं सः जानीयात्, स्वरीतिं जानीयात्, स्व आचारान् सः जानीयात्, तस्य प्राचीनवाङ्मयस्य वैशिष्ट्यं सः जानीयात्। तदानीमेव पाठनसन्दर्भे कक्षायां सः परम्परायां वैज्ञानिकताम् आविष्कर्तुं शक्नोति। फॉर एग्जाम्पल, इदानीं वयं सर्वेपि आपोषणं कुर्वन्ति। आपोषणं किमर्थं कुर्वन्ति? ज्येष्ठाः कृतवन्तः इति वयमपि कुर्मः, वयमपि आचरामः, समीचीनं। परन्तु तत्र एका वैज्ञानिकता अस्ति। यथा वयम् आपोषणं कुर्मः, किमर्थं कुर्मः नाम कीटकाः न प्रविशेयुः इति, नाम तत्र इन्स्टिक्ट्स् अन्तः न प्रविशेयुः इति तत्र वैज्ञानिकता अस्ति। तत्र वयं वदामः, छात्राः अवगच्छन्ति, ओहो दिस् इस् IQS, दिस् इस् इण्डियन् नालेड्ज् सिस्टम्। अस्माकं प्राचीन व्यक्तयः, प्राचीन जनाः एवं रूपेण यद्यद् कृतवन्तः तत्र वैज्ञानिकता वर्तते। ते केवलम् ऊहां कृत्वा केवलं सर्वे आचरन्ति इति न आचरितवन्तः। तेन समाजस्य स्वस्य विकासः भवति इति चिन्तितवन्तः। हिताय ते आचरणादिकं कृतवन्तः। फॉर एग्जाम्पल, गृहस्य पुरतः तत्र गोमयं संस्थापयन्ति। किमर्थं न वयं सर्वेपि जानीमः, बाह्यात् अन्तः किमपि न प्रविशेयुः इति। तथैव अन्यदेकम् अहम् एग्जाम्पल् वदामि। यत्र तत्र गृहे ज्येष्ठाः भवन्ति, अस्माकं पितामहः भवतु एवं पितामही भवतु, ज्येष्ठाः किं कुर्वन्ति, एकं बृहत् चलक कलशं स्वीकृत्य मध्ये मध्ये किञ्चित् जलं पिबन्ति। किमर्थम्? एकवारमेव पातुं शक्नुवन्ति खलु। नो चेत् इदानीं यथा वैद्याः वदन्ति एकवारं जलम् अधिकं पिबतु, 5 लीटर्स् 6 लीटर्स् इति, सर्वेपि जनाः अधिकं जलं पिबन्ति। यदि केचन जलमेव न पिबन्ति, अधिकं जलं पिबामः समस्या, न्यूनं जलं स्वीकुर्मः सापि समस्या एव। तर्हि कथं जलं स्वीकरणीयं? प्राचीनाः भारतीयाः जानन्ति। अतः एकं बृहत् कलशं संस्थाप्य मध्ये मध्ये जलं पिबन्ति। पाठनसन्दर्भे अस्माकं गुरवः अपि ओरियण्टल् कलाशालायां तत्र यत्र वयम् अधीतवन्तः मध्ये मध्ये किञ्चित् पीतवन्तः। तर्हि तत्र वैज्ञानिकता किम् अस्ति? आयुर्वेदशास्त्रे अस्ति। एकं सुन्दरं श्लोकमस्ति। अत्यम्बुपानेन न पच्यते अग्निः, अनम्बुपानेन स एव दोषः, तस्मान्नरैवह्निविपाकहेतोः पुनः पुनः वारि पिबेद भूरि इति कश्चन श्लोकः। यदि भवान् अधिकं जलं स्वीकरोति चेत् जठराग्निसमस्या भवति। यदि भवान् जलं किमपि न स्वीकरोति चेत् पुनः सा एव समस्या भवति। तर्हि किं करणीयं? पुनः पुनः वारि पिबेद भूरि, थोड़ा थोड़ा पानी पीना है, ऐसा करके एवं आयुर्वेद शास्त्रम् एवं वदति। तर्हि भवन्तः पश्यन्तु, प्राचीनज्ञानपरम्परायां कीदृशी वैज्ञानिकता वर्तते, तेषाम् आचारेषु कथं वैज्ञानिकता वयं द्रष्टुं शक्नुमः। तर्हि एतत् सर्वमपि संस्कृतशिक्षकः जानीयात्। संस्कृतशिक्षको भूत्वा भवान् किं कुर्वन् अस्ति नाम, यथा संस्कृतस्य संरक्षणम् अस्माभिः करणीयं, तथैव भारतीयज्ञानपरम्परायाः संरक्षणम् अस्माभिः करणीयम्। भवान् सुभाषितश्लोकं पाठयतु, नो चेत् काव्यं पाठयतु, नो चेत् नाटकं पाठयतु। पाठनात् पूर्वं भवता चिन्तनं करणीयम्, एतत् किम् उद्दिश्य अस्माकं ऋषयः उक्तवन्तः, अस्माकं कवयः उक्तवन्तः। फॉर एग्जाम्पल वदामि, एतावता कुत्रापि हाउ टू गेट नॉलेज इति प्रश्नस्य समाधानं नास्ति। भवन्तः पश्यन्तु, आङ्ग्लभाषायाम् अन्यासु भाषासु कुत्रापि भवन्तः अन्वेषणं कुर्वन्तु, वयं कथं ज्ञानं प्राप्तुं शक्नुमः इति प्रश्नस्य उत्तरं साक्षात् उत्तरं कोऽपि उक्तवान् वा? भिन्न भिन्न
रिसोर्स् इति वदन्ति, परन्तु अस्माकं सुभाषितग्रन्थेषु उत्तमरूपेण कश्चन उपायः तत्र प्रतिपादितः। हौ टु गेट् नालेड्ज् इति प्रश्नस्य एकं सुभाषितश्लोकं समाधानम्। आचार्यात् पादमादत्ते पादं शिष्य स्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च। 25% आचार्यात्, 25% स्वमेधया स्वप्रयत्नेन स्वाभ्यासेन, 25% सब्रह्मचारिभ्यः, वी आर गेटिंग नॉलेज कोलीग्स एंड अदर स्टूडेंट्स एवं मित्राणि बान्धवाः परिवारजनाः सर्वेपि तत्र अन्तर्भवन्ति। अनन्तरं पादं कालक्रमेण च। कालक्रमेण नाम कालान्तरे भवान् यत्र यत्र गच्छति, यत्र यत्र पश्यति, यत्र यत्र शृणोति, यद्यद् भवान् अनुभवं प्राप्नोति, यथा शिक्षा आजीवन प्रचाल्यमान प्रक्रिया इति उच्यते खलु, तत्र 25% ज्ञानं भवान् प्राप्नोति। अनेन 100% नालेड्ज् अस्माभिः प्राप्यते। पश्यन्तु कथं द्रष्टुं श्रोतुम् अनुष्टुं श्लोकः, परन्तु तत्र वैज्ञानिकता कथमस्ति। एकं ज्ञानं, सम्पूर्णज्ञानं प्राप्तुम् एकः उपायः तत्र प्रतिपादितः। तद् वयं किमर्थं न वदामः संस्कृतशिक्षको भूत्वा? तदानीं सुभाषितग्रन्थानाम् उपरि गौरवभावना आगच्छति। नो चेत् मम गुरुः पाठितवान्, अहमपि एवमेव पाठयामि, तद् नास्ति खलु। तत्र विद्यमान वैशिष्ट्यं वयं वदामः, तत्र विद्यमान औन्नत्यं वयं ज्ञापयामः। केवलं नाटकं पाठयामः, नाटकं तत्र प्राकृतिकं किं प्रतिपादितवान् कालिदासः। अभिज्ञानशाकुन्तलं नाम शकुन्तला दुष्यन्तयोः मध्ये विद्यमान एका कथा, परन्तु तत्र कालिदासस्य चिन्तनं किम् आसीत्, कालिदास कया दृष्ट्या तद् नाटकं रचितवान्, कालिदासस्य चिन्तनं किम् आसीत् तत्र अस्माभिः पाठनीयम्। तदानीमेव भारतीय ज्ञानपरम्परा वैशिष्ट्यं ते जानन्ति। प्राकृतिक सौन्दर्यं वर्णितवान् सम्पूर्णम्। एकम् आश्रमं कथं भवति, आश्रमे विद्यमान जनाः किं चिन्तनं कुर्वन्ति, कथं तत्र जन्तवः कथं भवन्ति, प्राकृतिक सौन्दर्यम्। अनन्तरं भवान् यदि कुमारसम्भवं पाठयति, नो चेत् उत्तररामचरितं भवान् पाठयति, तर्हि तत्र विद्यमान मनोवैज्ञानिक अंशाः कथं प्रतिपादितवन्तः, तत्र सैकालजिकल रूपेण उत्तररामचरितं कथं वयं पाठयितुं शक्नुमः। ऑब्जर्वेशन मेथड मध्ये लोपाः सन्ति इति वयं ज्ञातुं शक्नुमः। ऑब्जर्वेशन मेथड द्वारा सम्पूर्णं यद् इन्फर्मेशन् अस्माभिः प्राप्यते तद् 100 to 100% समीचीनं न, तत्र 50% स्वीकर्तुं शक्यते। तर्हि ऑब्जर्वेशन मेथड द्वारा अस्माभिः सर्वदा रिजल्ट् न वक्तव्यम् एतद् करेक्ट् इति। तत्र उत्तररामचरिते बहवः श्लोकाः तादृशश्लोकाः वर्तन्ते। शोकसंतप्तः रामः तत्र सीता विषये शोकसंतप्तः रामः कथं चिन्तितवान्, तस्य चिन्तनं कथम् आसीत्, ऑब्जर्वेशन मेथड। तत् रामः तत्र भवति खलु, बकः परमधार्मिकः इति प्रयोगं कृतवान्। किमर्थं तथा परमधार्मिकः भवति वा? बकः न भवति, परन्तु साक्षात् रामः एवम् उक्तवान् नाम तत्र ऑब्जर्वेशन मेथड मध्ये तस्य एवम् अस्ति वस्तुतः। अतः एवमेव अन्ये इदानीम् इतोपि एकं वक्तव्यमस्ति, शिक्षणे गुणवत्ता। एतत् अत्यन्तं प्रधान अंशः भवति संस्कृतशिक्षकाणाम् एवं कर्तव्येषु। गुणवत्ता नाम क्वालिटी इति वयं वदामः। तत्र पकारत्रयं भवति, प्री, प्रोसेस्, पोस्ट। गुणवत्ता गुणवत्ता किमर्थं? प्री नाम पाठनात् पूर्वं, पाठनसन्दर्भे, पाठनसमाप्तेः परं गुणवत्ता विषये अस्माभिः अवश्यं चिन्तनं करणीयम्। इदानीम् ऐ एम् नाट् क्रिटिसैस् एनिवन्, सर्वेपि संस्कृतशिक्षकाः एव न, अन्येपि शिक्षकाः किं चिन्तनं कुर्वन्ति नाम कक्षायां प्रविश्य केवलं व्याख्यानं कुर्मः चेत् ओह् वयम् उत्तमशिक्षकाः, बट् दिस् इस् नाट् एनफ्। एतद् पर्याप्तं न भवति। केवलम् अहं व्याख्यानं कृत्वा आगच्छामि, पाठनं कृत्वा अहं पाठयित्वा व्याख्यानं कृत्वा अहं बहिः आगच्छामि इति भवान् यदि चिन्तयति चेत् तर्हि भवान् उत्तमशिक्षकः न भवति। तर्हि किं करणीयं? किं करणीयम्? एकवारं वयं चिन्तनं कुर्मः चेत् तत्र बहवः विषयाः तत्र वर्तन्ते। उदाहरणार्थं वदामि, सः प्रतिदिनं कथं पाठनीयं, भिन्नभिन्नविधीन् उपयुज्य पाठनीयम्। उदाहरणार्थं वदामि, केवलं व्याख्यानेन विषयवस्तुनः प्रतिपादनं भवतु इति अद्यतनकाले न चिन्तनीयं। छात्राः वैविध्यम् इच्छन्ति। छात्राः इदानीं किं चिन्तनं, छात्राः अस्माकम् अपेक्षाः चतुराः सन्ति। इदानीं
तर्हि छात्राः वैविध्यं वाञ्छन्ति सर्वदा। तर्हि तर्हि संस्कृतशिक्षको भूत्वा अस्माभिः किं करणीयं नाम एकस्मिन् दिने परिसरे भ्रमणं कृत्वा पाठनीयम्। परिसरे विद्यमानवातावरणं प्रदर्श्य भवान् पाठयतु। द्वितीयदिने बहिः मुक्तवातावरणे भवान् पाठयतु। तृतीयदिने भवान् ICT उपयुज्य पाठयतु। ICT उपयुज्य भवान् पाठयतु। चतुर्थे दिने को-करिकुलम् एक्टिविटीस् सहयोगपाठ्यक्रमाः बहवः भवन्ति तत्र। अनन्तरं पञ्चमे दिने तावत् किञ्चित् भाषाभ्यासं करोतु, कारयतु। अनन्तरम् अपरस्मिन् दिने भिन्नभिन्नकार्यक्रमान् एवम् अभिनयकौशलम् आधारीकृत्य तादृशरूपेण भवान् शिक्षयति चेत्, पाठयति चेत् कक्षाशिक्षणम् इतोपि रमणीयं, सक्रियात्मकं, सुन्दरमयं भवति। यतः सर्वेपि इदानीं वयं किं कुर्मः, एकवारं वयं सम्यक् अभ्यासं कृत्वा व्याख्यानं कृत्वा आगच्छति, तदेव व्याख्यानं बच्चों के सामने छात्राणां पुरतः कुर्मः। परन्तु इदानीं छात्राः तथा न सन्ति। ते इदानीं बहु अग्रे चिन्तनं कुर्वन्ति, सर्वदा वैविध्यं वाञ्छन्ति। हर दिन उसको नया नया चीज के लिए वो एवं चिन्तनं कुर्वन्ति। अनन्तरम् अन्यः कश्चन विषयः, संस्कृतशिक्षकः नाम कूपस्थमण्डूकः न स्यात्। यदि कूपस्थमण्डूकः भवति, भारतीयज्ञानपरम्परायाः आनयनं नैव सम्भवति। तर्हि कथम् अपडेट् नालेड्ज् स्यात्? अपडेट् नालेड्ज् नाम सर्वदा अतएव एक सन्दर्भे अहं वदामि, अधीयानो बहून् ग्रन्थान्, सेव्यमानो बहून् गुरून्, लोकमानो बहून् देशान्, बहुज्ञो जायते नरः। एकः नरः कदा बहुज्ञः भवति नाम अधीयानो बहून् ग्रन्थान्, सेव्यमानो बहून् गुरून्, लोकमानो बहून् देशान्, बहुज्ञो जायते नरः। तर्हि एकस्य विषयस्य कृते भवान् एकमेव पुस्तकं पठति चेत् तेनापि व्याख्यानं सम्भवति, परन्तु तद् न, बहूनि पुस्तकानि पठित्वा छात्राणां पुरतः उपस्थापनीयम्। सेव्यमानो बहून् गुरून् नाम ये ये अस्माकं कृते ज्ञानं प्रयच्छन्ति ते सर्वेपि गुरवः एव। लोकमानो बहून् देशान्, यू हाव् टु अप्रोच ऑल सोर्सेस्। फॉर एग्जांपल वदामि, वार्तापत्रिकां पठामः, तत्र एकः आतङ्कवादिविषये भवान् अद्य पठितवान्, आतङ्कवादिविषये भवान् पठितवान्। तर्हि छात्राणां पुरतः कथं भवान् अपडेट् नालेड्ज् नयति एतद् विषयं स्वीकृत्य? एकं तु वार्ता श्रावणीया छात्रेभ्यः, व्यक्तित्वप्रतिपादनसन्दर्भे एतादृश अंशं स्वीकृत्य भवान् पाठयितुं शक्नोति खलु। यदि भवान् सैकालजि पाठयन् अस्ति, तर्हि वार्तापत्रिकायाम् एका घटना भवता दृष्टा, तर्हि तां घटनां भवान् कक्षायां कथं प्रतिपादयति? एकं तु वार्ता श्रावणीया, द्वितीयं तावत् व्यक्तित्वम् अप्लै कृत्वा भवान् वक्तुं शक्नोति, एवं रूपेण न भवितव्यम्। तद् अपडेट् नालेड्ज् भवति। परन्तु इदानीं वयं किं कुर्मः, कक्षायां गत्वा 25 वर्षेभ्यः अहं पाठनं कुर्वन् अस्मि, मम तादृश अनुभवः वर्तते, अहं पुस्तकं विना पाठयामि। भवतु समीचीनं, तत् पुस्तकं विना भवान् पाठयति, किमपि उपकरणं विना भवान् पाठयति, परन्तु गच्छता काले किं जायमानमस्ति नाम सर्वेपि छात्राः नूतनं वाञ्छन्ति, सर्वदा नूतनं। तदेव अनुसन्धानं नाम नूतनतथ्यानाम् अन्वेषणम् इति भवति खलु। नूतनतथ्यानि नाम प्राचीनतत्त्वानि यानि तत्त्वानि भवन्ति, तेषु तत्त्वेषु नूतनत्वं कुत्र अस्ति? पुराणमित्येव न साधु सर्वमिति उच्यते खलु। सर्वदा अस्माभिः नावीन्यम् आनेतव्यं, नावीन्यम् एवम् अस्माभिः चिन्तनं करणीयम्। अतः किं करणीयं, कक्षायां नूतन विधीन् प्रयुज्य भवान् पाठयेत्, नूतन प्रविधीन् उपयुज्य भवान् पाठयेत्। सर्वदा ICT इदानीं सर्वत्र ICT इति वयं लज्जाम् अनुभवामः। संस्कृतशिक्षको भूत्वा अहम् ICT न जानामि इति नास्ति। संस्कृतशिक्षकः नाम सः सर्वज्ञः स्यात्, भारतीयज्ञानपरम्परा स्यात्, परम्परायाः वैज्ञानिकता सः जानीयात्, स्वरीतिं जानीयात्, स्व आचारान् जानीयात्, स्वसंस्कृतिं जानीयात्, पुनः तेषाम् अनुप्रयोगः अपि सः जानीयात् तत्र कक्षायाम्। अनन्तरं शिक्षणे गतिविधयः नाम किं पाठनीयं, कथं पाठनीयं, केन प्रकारेण पाठनीयं, किम् उपयुज्य पाठनीयम्। एतत् शिक्षणे यानि नूतनतत्त्वानि समागच्छन्ति, तानि सर्वाण्यपि भवता आश्रयणीयानि भवन्ति।
तदानीमेव अस्माकं भारतीय ज्ञानपरम्परा प्राचीन पूर्वजानां महत्त्वं ते जानन्ति। इदानीम् अन्यदेकम् एग्जाम्पल् वदामि। तत्र किम् इन्सैट् लर्निङ्ग् इति वयं वदामः सैकालजि मध्ये। इन्सैट् लर्निङ्ग् नाम आन्तरिकम् इति वयं वदामः, अन्तर्दृष्टिः इति वदामः। इन्सैट् लर्निङ्ग् नाम अन्तर्दृष्टिः। अन्तर्दृष्टिः नाम आत्मावलोकनं न, अन्तःदृष्टिः नाम। अंतर्दृष्टि नाम एकं पुस्तकं भवान् पठति चेत् कीदृशी भावना भवतः मनसि उत्पद्यते। फॉर एग्जांपल भगवद्गीतां स्वीकुर्मः। भगवद्गीतां एकवारं भगवद्गीतां पठामः, श्रीकृष्णार्जुन संवादः अस्माभिः ज्ञायते। सायो भगवद्गीता द्वितीयवारम् एकवारं वयं पठामः, तत्र मैनेजमेंट स्किल्स वर्तन्ते इति अस्माभिः द्रष्टुं शक्यते। तृतीयवारं भगवद्गीतां पठामः, अरे जीवने एषा समस्या आगच्छति चेत् समस्यायाः समाधातुम् एवं दातुं शक्नुमः वयम् इति भवति। चतुर्थे एवं पुनः पुनः पञ्चवारं षड्वारं यदि वयं पठामः, यदा यदा भवान् पठति तदा तदा भवतः अन्तः नूतन नूतन प्रकल्पाः आगच्छन्ति। भगवद्गीता अतएव सर्वेषां महापुरुषाणामपि आदर्शग्रन्थः भवति भगवद्गीता। सर्वेपि उक्तवन्तः, बहुषु सन्दर्भेषु अस्माकं समस्यानां निवारणं भगवद्गीता द्वारा एवं निरूपितं, तत्र निराकृतम् अस्ति। भगवद्गीता द्वारा साधितमिति महात्मा गान्धी इत्यादयः महापुरुषाः उक्तवन्तः। किमर्थं? यदा यदा ते पठन्ति स्म तेषाम् अन्तःदृष्टिः परिवर्तनं जातमस्ति। इन्सैड् लर्निङ्ग् यदि अन्तःदृष्टिम् एवम्, ओहो एवं जीवने एतस्याः अर्जुनम् आधारीकृत्य कृष्णः एवं निरूपितवान् तस्मिन् समये प्रायः। तर्हि जीवने मम मित्रस्य कृते एषा समस्या आगच्छति चेत् समस्यायाः निवारणम् एवं कर्तुं शक्नुमः इति भावना अस्माकं मनसि एवं भवति। अनन्तरं संस्कृतशिक्षकः नाम एतद् किमर्थम् अहं वदामि, भारतीयज्ञानपरम्परा नाम पूर्वमे उक्तवान्, सम्प्रदायाः आचाराः ये विषयाः ते प्रतिपादिताः, साम्प्रतिककाले आधुनिकाः क्रिटिसैस् कुर्वन्ति, ते न जानन्ति, वस्तुतः ते न जानन्ति। फॉर एग्जाम्पल् एकं वदामि, शिक्षकः समाजे विद्यमान अपवादान् दूरीकुर्यात्। या भारतीय ज्ञानपरम्परायाः उपरि ये ये अपवादाः वर्तन्ते समाजे, यथा यथा विमृश्यन्ते जनाः, तेषां समाधानं भवता देयं, भवता उत्तरदायित्वं तत् संस्कृतशिक्षकस्य कर्तव्यानि। फॉर एग्जाम्पल् अत्र वक्तव्यं वा न वक्तव्यं न जानामि, कुलविवक्षता विषये वर्तते। सर्वेपि एतद् आधारीकृत्य तत्र भिन्न भिन्न रूपेण प्रतिपादनं कुर्वन्ति। तत्र ब्राह्मणो मुखमासीत्, बाहु राजन्य ऊरु तद्वैश्यः पद्भ्यां शूद्रो अजायत, एतत् सर्वं कथनस्य आवश्यकता नास्ति, परन्तु सर्वेपि एवं रूपेण चिन्तनं कुर्वन्ति। परन्तु अस्माकं भारतीय ज्ञानपरम्परायां प्राचीनकाले कुलविवक्षा नास्ति, कुलव्यवस्था नास्ति, वर्णव्यवस्था आसीत्। भवन्तः अब्जर्वेशन् कुर्वन्तु, कुलव्यवस्था वर्णव्यवस्था। वर्णव्यवस्था नाम समाजे सुचारुरूपेण जीवनं यापयितुं कल्पिता एका उत्तमा आदर्शनीया व्यवस्था भवति वर्णव्यवस्था। परन्तु अस्माभिः किं क्रियते, तत्र कुलव्यवस्था इति नाम संस्थाप्य कोलाहलं कुर्वन्तः भवामः, परन्तु तत्र वर्णव्यवस्था प्रतिपादिता। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः इति उक्तवान्। तत्र एकस्य वर्गस्य वा द्वितीयवर्गस्य तत्र एवं कंपेयर न कृतवान्। भवतां गुणकर्मानुगुणम् एवं करणीयं। तद् किमर्थं? समाजे सुचारुरूपेण जीवनं यापयितुम् एषा वर्णव्यवस्था कल्पिता। तत्र मॉडर्न, अतः संस्कृतशिक्षकः किं करणीयं पाठनसन्दर्भे, भो छात्राः तत्र वर्णव्यवस्था नाम भवन्तः चिन्तनं कुर्वन्तु। एकं तत्र भवति खलु, एकः वर्गः द्वितीयवर्गः अस्ति खलु, ये ब्राह्मणाः भवन्ति टीचर्स्, अनन्तरं ये क्षत्रियाः भवन्ति ते प्रोटेक्टर्स्, ये वैश्याः भवन्ति बिजनेसमैन्स्, ये शूद्राः भवन्ति दे आर् एम्प्लायीस्। एवं वक्तुं शक्यते खलु। ब्राह्मणाः ज्ञानं प्रयच्छन्ति, सो दे आर् टीचर्स्। तर्हि क्षत्रियाः संरक्षणं कुर्वन्ति, क्षत्रियस्य लक्षणं तदेव भवति, दे आर् प्रोटेक्टर्स्। तर्हि शूद्राः एम्प्लायीस्, अनन्तरं एते बिजनेसमैन्। किमर्थम् एवं रूपेण न वदामः वयं? तदानीं छात्राः अवगच्छन्ति भारतीय ओहो तेषां चिन्तनम् एवं सुचारुचिन्तनम् आसीत्, सुहृच्चिन्तनम् आसीत्,
इति एवं रूपेण चिन्तनं कुर्वन्ति। अतः सर्वदा संस्कृतमहत्त्वविषये अहं वदामि। संस्कृतस्य महत्त्वं सर्वेपि सर्वदा भिन्न-भिन्नरूपेण वदन्ति। तत्र ये जब तक गुरुजी नहीं आए हैं, देखिए आज गुरुजी का व्याख्यान बहुत अद्भुत व्याख्यान था और हम लोग बहुत से जो शिक्षकों के कर्तव्य हैं, इससे बहुत अधिक हम लोग लाभान्वित होंगे कि हम लोग का आगे कैसे बच्चों को अपने क्लास में बनाए रखना है, कैसे अनुशासन रखना है, कैसे हमें पाठ्य बिंदुओं को ध्यान देना है, कैसे पढ़ाना है। आज गुरुजी के श्रीमुख से हम लोग बहुत इससे लाभान्वित होंगे। जो शिक्षक हैं, जो आने वाले जो नूतन हमारे शिक्षक हैं, कैसे पाठ्य बिंदुओं को तैयार करना है, क्या क्या क्लास में कक्षा में ध्यान देना है, इस चीज विषयों को हम लोग आज गुरुजी से श्रीमुख से सुन करके काफी इससे लाभान्वित होंगे। आप लोग से निवेदन है कि आप लोग इस वीडियो को अधिक से अधिक लोगों के पास शेयर करें, जिससे जो इसके हकदार हैं, जो इसके आप लाभ उठा सकें। जितने ही लोगों के पास जाएगा उतने ही लोग इसका लाभ उठा पाएंगे। इसलिए आप लोग अधिक से अधिक शेयर करें, अधिक से अधिक पास लोगों के पास पहुंचे और आप संस्कृत शौर्यम अनुसंधान संस्थान के आप YouTube चैनल पर भी जाकर के इस वीडियो को प्राप्त कर सकते हैं। कथनस्य मध्ये क्षमां याचे। एवं नाम राष्ट्रीयशिक्षानीतौ भारतीयज्ञानपरम्परा नाम किमपि अन्यत् किमपि चिन्तनं नास्ति। सर्वत्र IQS चलति नाम एतत् सर्वेषां भारतीयानाम् उत्तरदायित्वम् अस्ति। केवलं संस्कृतशिक्षकाः इति अहं मेन्शन् कृतवान्, परन्तु ये भारतीयाः सन्ति तेषां सर्वेषाम् उत्तरदायित्वम् अस्ति भारतीयज्ञानपरम्परा संरक्षणम्। यतः मम गुरवः एकं श्लोकं रचितवन्तः। संस्कृतभाषायाः महत्त्वं नाम यत् संस्कृतं निखिलभूतलमानवानाम् आनन्दसौधतुलितं पुरुषार्थमूलं यद् भारतीय जनमानस गाङ्गतोऽयं तस्मै स्पृहां कुरुतहे वरभारतीयाः इति। यद् संस्कृतं निखिलभूतलमानवानां प्रपञ्चे विद्यमान सर्वेषां जनानाम् एकम् आनन्दसौधं भवति संस्कृतं। किमर्थं? सर्वाः भाषाः वर्तन्ते, बह्व्यः भाषाः सन्ति। संस्कृतभाषायाः महत्त्वं किमर्थं नाम संस्कृतभाषायामेव पुरुषार्थमूलं साधयितुं शक्नुमः। पुरुषार्थप्राप्ति कुत्र प्राप्यते अस्माभिः? केवलं संस्कृतभाषायां। तत्रापि यद् भारतीय जनमानस गाङ्गतोऽयं, तत्र सर्वेपि मानवाः वर्तन्ते, परन्तु भारतीयानाम् इतोपि उत्तरदायित्वम् अस्ति। यथा गङ्गानदी पवित्रमयी भवति, तदनु संस्कृतभाषायाः संस्करणं संरक्षणम् अस्माभिः करणीयमिति तत्र एवम् उक्तमस्ति। अतः भारतीयज्ञानपरम्परायाः संरक्षणम् अस्माभिः अवश्यं तत्र करणीयं। अतएव अहं वदामि, यत्किमपि वयं पाठयामः छात्राणां, काव्यं वा नाटकं वा, तद् गद्यकाव्यं वा खण्डकाव्यं वा, नो चेत् शैक्षिकसम्बद्धविषयाः भवतु नाम, तत्र आदौ अस्माकं पूर्वजानां चिन्तनं कथमासीत् एतस्मिन् विषये, ते किं किं चिन्तनं कृतवन्तः, कथं वर्णमाला अध्यापनं कृतवन्तः। भवन्तः पश्यन्तु, तत्र केवलं हृदयशब्दम् इति वयं स्वीकुर्मः। अत एव अमरकोशे बहुविध वैज्ञानिकता दृश्यते इति वदन्ति। अष्टाध्यायी जगन्माता अमरकोशो जगत्पिता नाम केवलम् अमरकोशम् आधारीकृत्य शताधिक अनुसन्धानकार्याणि वयं कर्तुं शक्नुमः। केवलं वृक्षवर्ग भवति, तद् एकं टापिक् स्वीकृत्य कीदृश नामानि दत्तानि, तत्र किमर्थं तथा दत्तमस्ति, तत्र अनुसन्धानं कर्तुं शक्यते अस्माभिः। अतः हृदयशब्दम् इति वयं पश्यामः, तत्र वैज्ञानिकता दृश्यते। हृयि हरणे दाने यन् गतौ प्राप्तौ। हृदयः शब्दः नाम हृयि हरणे, हरति क्रिया प्रचलति, तद् गतौ प्राप्तौ। सूचितमस्ति, तद् भवति। अतः तत् यानि नामानि ते स्थापितवन्तः, तत्र तेषु तत्र वैज्ञानिकता वयं साक्षात्कर्तुं शक्नुमः। पदं वयं शृणुमः, अकार आरभ्य क्षापर्यन्तं ये वर्णाः भवन्ति तत्सर्वम् अक्षरमेव। अक्षरम् इति पदं तत्र कथं वैज्ञानिकता। अनन्तरं वर्णमाला अध्यापने वैज्ञानिकता। आ इ इति वदामः, तत्र पुरुषार्थप्राप्तिसूचितम्।
अकारद्वारा अम्मा इट्ला मातृभाषायाम् अहं वदामि, संस्कृतेन मातृभाषायाम् एवं तत्र प्रतिपादितमस्ति। अतः यद्यद् वयं फॉर एग्जांपल श्रीमद्भगवद्गीतां स्वीकुर्वन्तु, इदानीं सर्वेपि भवन्ति निर्देशनस्य पितामहः तत्र फ्राङ्क् पार्सन् इति वदन्ति। फ्राङ्क् पार्सन् आधुनिककाले निर्देशनस्य पितामहः भवतु नाम चिन्ता नास्ति। उदाहरणरूपेण स्वीकुर्मः, प्रपञ्चस्य कृते एकं कश्चन निर्देशितग्रन्थः, एकं गैडेन्स् तत्र ततः वयं बहुविधरूपेण गैडेन्स् ततः प्राप्तुं शक्नुमः। युद्धविमुखम् अर्जुनं युद्धसम्मुखं प्रति प्रेरितवान्, तादृश गैडेन्स् कुत्रापि लभ्यते वा? अतः एकवारं वयं अवलोकयामः, ये संस्कृतशिक्षकानां बहूनि कर्तव्यानि सन्ति। अहं सामान्यतया यथा चर्वितचर्वणवत् न भवति इति धिया शिक्षणे गुणवत्ता, शिक्षणे गतिविधयः, शिक्षणे ICT प्रयोगः, एवं परम्परायाः वैज्ञानिकता, एवं भारतीयताः यानयनम्, एतत् सर्वम् अस्माभिः अवश्यं तत्र पालनीयम्, अवश्यं तत्र आचरणीयं। तदानीमेव संस्कृतजगति प्रपञ्चे सर्वेपि जानन्ति भारतीयज्ञानपरम्परायाः वैशिष्ट्यम् इति उक्त्वा इदं वाक्यं वदाम्येहं पदे पदे, भारते संस्कृतं भाति, संस्कृते भाति भारतम् इति उक्त्वा एतद् सुहृत् अवकाशं दत्तवद्भ्यः संस्कृतशौर्यम् अनुसन्धान संस्थान ये अध्यक्षाः सन्ति आचार्य लीलाप्तिबारी महोदयाः, एवमेव ये संयोजकाः सन्ति राजकुमार महोदयाः, तेभ्यः पुनरेकवारम् आर्द्रान् धन्यवादान् व्याहृत्य विरमामि। बस गुरु जी आप अपना आशीर्वाद बनाए रहें। आज बहुत अच्छा, हम लोग को नए नए विषयों को आज सुनने का बहुत परम सौभाग्य था। और हम तो गुरु जी के कोरोना काल में 1-2 व्याख्यान सुने भी थे, और गुरु जी के बारे में इनके शिष्यों के माध्यम से भी हम सुनते थे, हम व्याख्यान से भी आज हम लोग फिर एक बार आशीर्वाद मिला गुरु जी का, और सभी लोग इससे लाभान्वित होंगे। बहुत बहुत धन्यवाद गुरु जी। इतना अमूल्य समय है कि आपके लिए, क्योंकि अभी जाना भी है आपको 6 बजे, तो इसलिए संस्कृत सौर्यम के लिए गुरु जी अपना आशीर्वाद बनाए रहें और अपना स्नेह आशीर्वाद बनाए। धन्यवाद। धन्यवाद।